श्री गुरुभ्यो नमः। धर्मधेनुः स्वीये अन्तर्जालपुटे मया इतः प्राक् शास्त्रविद्यार्थिनां कृते ये शास्त्रपाठाः कृताः तान् पाठान् निवेशयति। श्रीमान् ए.एस्. बालसुब्रह्मण्य महोदयः मदीयान् पाठान् संगृह्य तेषां संस्कारञ्च यथावत् कृत्वा एतान् पाठान् अन्तर्जालपुटे निवेशयति। अस्य निवेशस्य उद्देश्यं किम् इति किञ्चित् चिन्तनीयम्। सामान्यतः जनानां भ्रान्तिर्माभूत् इति कृत्वा मया इदं स्पष्टीकरणम् अत्र प्रस्तूयते। ये सामान्यजनाः मदीयान् उपन्यासान् शृण्वन्ति तेषां कृते एते पाठाः सहजतया अवगन्तुं शक्याः न भवन्ति। ये आदितः एव गुरूणां सकाशे शास्त्राभ्यासं कुर्वन्ति ते एव मदीयान् इमान् पाठान् श्रुत्वा अवगन्तुं प्रभवन्ति। यतः मया एते पाठाः तादृशान् विद्यार्थिनः एव पुरतः उपवेश्य कृताः सन्ति ये आदितः आरभ्य शास्त्राभ्यासे रताः सन्ति। तादृशाः विद्यार्थिनः स्वेन ज्ञाते विषये ग्रन्थपङ्क्तीनां विवरणं नेच्छन्ति इति कृत्वा यत्र विद्यार्थिनां मुखदर्शनेन विषयस्य ज्ञातत्वम् अवगतं तादृशानि स्थलानि विहाय यत्र तेषां सन्देहस्य अवसरः तादृशान् एव अंशान् गृहीत्वा मया एतेषु पाठेषु विवरणं कृतम् अस्ति। अतः प्रथमतः आरभ्य ये शास्त्रे प्रवेशं वाञ्छन्ति तेषां कृते इमानि ध्वनिमुद्रणानि न तथा उपयोगाय कल्पेरन्। एवं चेत् किमर्थम् एतेषां पाठानाम् अन्तर्जालपुटे निवेशः क्रियते इत्युक्ते ये प्रथमतः आरभ्य गुरूणां सकाशे शास्त्रपाठं श्रुत्वा कालान्तरे पुनः श्रोतुमिच्छन्ति
तेषां कृते एते पाठाः पूर्वगृहीतस्य अर्थस्य दृढीकरणाय, क्वचित् क्वचित् विस्मृतस्य अर्थस्य पुनस्मारणाय च उपयुक्ताः भवेयुः। एवञ्च इदम् अस्माभिः सामान्य जिज्ञासूनां कृते स्पष्टीक्रियते यत् एतेषां पाठानां श्रवणे स्वस्य उपयोगः भवेत् न वा इत्येतत् निर्धार्यैव तैः पाठश्रवणे प्रवृत्तिः सम्पाद्या इति। अन्यथा पाठस्य श्रवणे सत्यपि प्रयोजनं न लभ्यते इति ते खिन्नाः न भवेयुः इति दृष्ट्या मया इदं स्पष्टीकरणं सर्वेषां समक्षं प्रस्तुतम्। अस्तु, एतेषां पाठानाम् अन्तर्जालपुटे निवेशः करणीयः इति तु मम कोऽपि सङ्कल्पः नास्ति। तथापि बालसुब्रह्मण्यन् महोदयेन महता परिश्रमेण यदिदं कार्यं कृतम्, अस्य उपयोगः यदि योग्यानां जिज्ञासूनां भवति तर्हि अहम् अवश्यं प्रमोदम् अनुभविष्यामि। ईश्वर कृपया एते पाठाः जिज्ञासूनाम् उपयोगाय भवेयुः इति आशासे। शुभम्।